ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र गतप्रकरणं पठितवन्तः। रक्ताद्यर्थकप्रकरणं तस्य समापनं कृतवन्तः। तस्य पञ्चविंशः पाठः अन्तिमः पाठः अस्माकं प्रवृत्तः। तत्र अस्माभिः सूत्राच्च कोपधात् इति सूत्रं पठितं, तस्य उदाहरणानि पठितानि। तत्र सूत्रवाचिनः ककारोपधात् अध्येतृवेदुत्रिप्रत्ययस्य लुक् स्यात् इति तस्य अर्थः दृष्टः। तत्र 8 अध्यायाः परिमाणम् अस्य अष्टकं पाणिनेः सूत्रं। तदधीयते विदन्ति वा ये ते अष्टकाः इति तत्र दृष्टं, नाम रूपं साधितम्। एवमेव तत्र संख्याप्रकृतिकादिति वाच्यम् इति भाष्यस्य वचनमादाय, नाम संख्याप्रकृतिकादेव तत्र कोपधात् सूत्रवाचकात् शब्दात् तत्र नाम अध्येतृवेदितृप्रत्ययस्य लुक् भवति नान्यस्मात्। अतः माहावार्तिकः इत्यत्र अणः लुक् न भवति। एवमेव कालापकः इत्यत्रापि अणो लुक् न भवति इति तस्मिन् सूत्रे विशेषः दृष्टः। ततः परं सूत्रस्य नाम प्रकरणस्य अन्तिमं सूत्रं पठितम् अस्माभिः। छन्दोब्राह्मणानि च तद्विषयाणि इति। तत्र तन्नाम नाम छन्दोवाचकानि यानि ये शब्दाः वर्तन्ते, छन्दोवाचकाः ब्राह्मणवाचकाश्च, ते प्रोक्तप्रत्ययान्तानि यदि वर्तन्ते, तानि शब्दस्वरूपाणि छन्दोवाचकानि ब्राह्मणवाचकानि, तानि प्रोक्तप्रत्ययान्तानि तद्विषयाणि एव भवन्ति। अर्थात् तदधीते तद्वेद इति अर्थे यः प्रत्ययः उच्यते तत्प्रत्ययसहितानि एव ते प्रयुज्यन्ते, तद्विना न प्रयुज्यन्ते। यथा कठेन प्रोक्तम् अधीयते कठाः इत्येव प्रयोक्तुं वयं शक्नुमः। कठेन प्रोक्तुं कठः इति प्रयोक्तुं न शक्नुमः। तत्र क्रमः उक्तः। वैशम्पायनान्ते वासित्वात् तत्र णिनि प्रत्ययः, तस्य कठचरकार लुक् इत्यनेन लुक्, ततः अण् अर्थात् अध्येतृवेदितृ अण्, ततः प्रोक्ताल् लुक् इत्यनेन तस्य लुक् भवति इति। एवं खलु, नाम प्रत्ययः लुप्यते परन्तु तस्य अर्थस्तु तत्र तिष्ठत्येव किल। परन्तु विषयः कः सूत्रेण उक्तः, नाम छन्दोब्राह्मणानि शब्दस्वरूपाणि प्रोक्तप्रत्ययान्तानि तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः विधीयते तत्तं प्रत्ययं विना न प्रयुज्यन्ते, नाम तमर्थं विना न प्रयुज्यन्ते इति कश्चन नियमः तत्र कृतः। अध्येतृवेदितृप्रत्ययं विना न प्रयोज्यानि इति नियमार्थं तत्सूत्रं तत्र उक्तं। सम्यक्। एवञ्च तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणस्य अस्माभिः उपसंहरणं गतपाठे कृतं। तस्य 25 पाठः सम्पन्नतां गतः। इदानीं वयं तद्धितस्य 4थं प्रकरणं प्रविशन्तः स्मः। सर्वादौ तु अपत्यादिविकारान्त अर्थसाधारणप्रत्ययः यस्मिन् प्रकरणे पठितः तत्प्रकरणं पठितं। द्वितीयम् अपत्याधिकारप्रकरणं पठितं। तृतीयम् अस्माभिः रक्ताद्यर्थकप्रकरणं पठितम्। अधुना अस्माभिः चातुरर्थिकप्रकरणं पठिष्यते, तस्य आरम्भः करिष्यते इति। सम्यक्। एवञ्च कथयति ग्रन्थकारः, अथ चातुरर्थिकाः इति। अथ इति शब्दः तत्र
मङ्गलार्थं प्रयुज्यते इति वयं जानीमः, अथवा आरम्भार्थम् उपयुज्यते, नाम तद् अव्ययम्, एवं खलु इति। नाम चातुरर्थिकप्रकरणम् इतः आरब्धं भवति इति। एवञ्च चातुरर्थिकप्रकरणस्य अपि च आहत्य तद्धितेषु चतुर्थस्य अस्य प्रकरणस्य अस्माभिः प्रथमः पाठः इदानीम् आरभ्यते। सम्यक्। तर्हि चातुरर्थिकप्रकरणे अस्मिन्, नाम अस्य आदौ तु विचारणीयमिदम्, अस्य प्रकरणस्य चातुरर्थिकप्रकरणम् इति नाम कुतः, एषा संज्ञा कुतः इति चेत् चातुरर्थिकशब्दस्य व्युत्पत्तिं यदि ज्ञातुं प्रयासं कुर्मः तदा स्पष्टता भवति। तत्र चत्वारः अर्थाः वर्तन्ते अस्मिन् प्रकरणे। ते चत्वारः अर्थाः आरम्भे एव अत्र प्रकरणे उक्ताः वर्तन्ते, तेषाम् उदाहरणान्यपि उक्तानि वर्तन्ते, तानि अस्माभिः अत्र द्रक्ष्यन्ते। कानि तानि? तदस्मिन् अस्ति इति देशे तन्नाम्नि, तेन निवृत्तं तस्य निवासः अदूरभवश्च। एतानि चत्वारि सूत्राणि, एतैः चतुर्भिः सूत्रैः चत्वारः विशिष्टाः अर्थाः अत्र उक्ताः वर्तन्ते। समीचीनं। तर्हि चत्वारः एते अर्थाः वर्तन्ते। तर्हि कथं चातुरर्थिक इति शब्दः कथं सिद्ध्यति इति चेत् चतुर्णाम् अर्थानां समाहारः चतुरर्थी। नाम अत्र कथं तत्र विग्रहः कर्तव्यः तत् पश्यन्तु। चतुर्णाम् अर्थानां समाहारः चतुरर्थी, चतुरर्थ्यां भवाः चातुरर्थिकः। तत्र अध्यात्मादित्वात् ठञ् प्रत्ययः तत्र भवति। तं प्रत्ययम् अग्रे पठिष्यामि। चातुरर्थिकशब्दस्य तत्र व्याख्यानम् अपि करिष्यति एषः व्याख्याता स्वयं करिष्यति, परन्तु अस्माभिः प्रकरणस्य आरम्भानुरोधेन तस्य चातुरर्थिकशब्दस्य अत्र अर्थः विग्रहपूर्वकम् उच्यमानं वर्तते। तर्हि चतुर्णाम् अर्थानां समाहारः चतुरर्थी। चतुर्थ्यां भवाः इत्यस्मिन् अर्थे चतुरर्थी इत्यस्मात् शब्दात् ठञ् प्रत्ययः, तत्र भवः इत्यस्मिन् अर्थे चतुरर्थी ठञ् आदिवृद्धिः, चातुरर्थी ठ इकादेश, चातुरर्थी इक भत्वात् ईकारलोपः, चातुरर्थ इक, चातुरर्थिक सुप्रत्ययः अथवा बहुवचने जस् प्रत्ययः, सस्य ऋत्वे विसर्गे पूर्वसवर्णदीर्घानन्तरं सस्य ऋत्वे विसर्गे चातुरर्थिकाः इति रूपं तत्र सिद्धं भवति इति। समीचीनम्। एवञ्च तत्र प्रकरणस्य नाम यद्वर्तते, शीर्षकं यद्वर्तते, आख्या या कृता अस्ति, तस्य विग्रहः अस्माभिः दृष्टः। इदानीं वयम् आदौ तान् चतुरः अर्थान् पठामः। तत्र क्रमशः अष्टाध्याय्याः क्रमानुसारेणैव तत् अर्थचतुष्टयविधायकं सूत्रं ग्रन्थस्य अत्र प्रकरणस्य अत्र आरम्भे पठितं वर्तते। गतप्रकरणे अन्तिमं च यत् सूत्रम् अस्माभिः पठितं, छन्दो ब्राह्मणानि च तद्विषयाणि, ततः अग्रिमम् एव इदं सूत्रं च भवति इति अपि अवधानं कर्तव्यम्। अर्थात् अष्टाध्यायिक्रमे सद्यः विच्छेदः नास्ति, तत्क्रमानुसारमेव वयम् अत्र पठन्तः स्मः इत्यर्थः। समीचीनं भवतु। तर्हि पदच्छेदः आदौ प्रथमं सूत्रं किं? तदस्मिन् अस्ति इति देशे तन्नाम्नि इति प्रथमं सूत्रं। तत्र पदच्छेदः द्रष्टव्यः। तत् इति प्रथमाविभक्तेः एकवचनम्, अस्मिन्
इति सप्तमी विभक्तेः एकवचनं। तत् इति नपुंसकलिङ्गे, प्रथमं पदं नपुंसकलिङ्गे, एवं किल? अस्मिन्, अस्मिन् इति इदं शब्दस्य सप्तमी विभक्तेः एकवचनम्। अस्ति, अस्ति इति क्रियापदं भवति, वयं जानीमः। अस् धातोः वर्तमाने लटि प्रथमपुरुषस्य एकवचने अस्ति इति क्रियापदं भवति। ततः इति इति अव्ययपदं, सम्यक्। ततः तन्नाम्नि, तन्नाम्नि इति नैव, इति एतदनन्तरं देशे इत्यपि पदम् अस्ति खलु। देशे, देशे इति देशशब्दस्य सप्तमी विभक्तेः एकवचनं भवति, अकारान्तपुल्लिङ्गस्य। एवं किल? पञ्चपदानि जातानि, षष्ठं पदम् अन्तिमं च वर्तते, तन्नाम्नि। अत्र तन्नाम, तन्नाम इति शब्दस्य नैव, तन्नामन् इति शब्दस्य नकारान्तस्य सप्तमी विभक्तेः एकवचने तन्नाम्नि इति रूपं भवति इत्यर्थः। समीचीनं। ततः सूत्रे एकस्मिन् पदे समासः वर्तते, तस्य विग्रहः द्रष्टव्यः। किं तद् पदं? तन्नाम्नि इति। तस्य कथं विग्रहः? तद् नाम यस्य, सः तन्नाम, तस्मिन् तन्नाम्नि इति। नाम तन्नाम शब्दः देशस्य विशेषणं। देशे तन्नाम्नि, अर्थात् देशे इति पदम् अस्ति खलु सूत्रे, तस्य विशेषणं भवति किं? तन्नाम्नि इति। प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यम्। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि अत्र अनुवर्तते। समर्थानां प्रथमाद्वा इति तु ज्ञातव्यमेव। सम्यक्। तर्हि अर्थः कः? तदर्थं व्याख्यातारं पश्यामि। व्याख्याता किं कथयति अत्र अर्थविषये? यतः मूले तु साक्षात् उदाहरणमेव दत्तं। व्याख्याता कथयति, अथ चातुरर्थिकान् प्रत्ययान् वक्तुम् उपक्रमते। नाम चातुरर्थिकप्रत्ययाः अग्रे वक्ष्यन्ते, तान् वक्तुम् उपक्रमते। उपक्रमते अर्थात् आरभते, आरम्भं करोति। उपक्रमो नाम आरम्भः इति। तदस्मिन्नस्ति इति सूत्रं पठितं। तदनन्तरं कथयति व्याख्याता, तदस्मिन्नस्ति इत्यर्थे, नाम तत् अस्मिन् अस्ति इति कश्चन अर्थः। सम्यक्। प्रथमोच्चारितात् प्रथमान्तात्, प्रथमोच्चारितात् प्रथमान्तात् इति अर्थः कुतः लब्धः? समर्थानां प्रथमाद्वा इति नियमः पूर्वं पठितः एव अस्ति अस्माभिः। अतः तत्र उच्यते प्रथमोच्चारितात् प्रथमान्तात्, नाम प्रथमान्तात् पदात्। यतः तत् इति प्रथमान्तं किल वर्तते। अणादयः स्युः इति, नाम उत्सर्गतया चेत् प्राग्दीव्यतोण् इत्यस्मात् इति नियमात् अणेव, अन्यथा विशेषेण कश्चन विहितश्चेत् तर्हि अग्रे वक्ष्यते एव, तर्हि सः प्रत्ययः तत्र भविष्यत्येव। नाम उत्सर्गस्य अपवादोऽपि तत्र भविष्यत्येव। सम्यक्। परन्तु नाम तदस्मिन्नस्ति इत्यर्थे एतावानेव अर्थः अत्र पर्याप्तः नास्ति। अत्र अन्यदपि किमपि उक्तमस्ति। तदस्मिन्नस्ति इत्यस्मिन् अर्थे प्रथमोच्चारितान्तात् अणादयः भवन्ति, सत्यं। परन्तु तत्र उच्यते प्रत्ययान्तेन प्रकृतिनामके देशे गम्ये इत्यर्थः। नाम प्रत्ययान्तं यत् शब्दस्वरूपम् अस्माकं सविधे लप्स्यते, यत् सेत्स्यति, तेन प्रकृतिनामके देशे, नाम यस्याः प्रकृतेः अस्माभिः प्रत्ययः करिष्यते, तत् प्रकृतिनामकः एव देशः यदि गम्यमानः भवति इति अर्थः सूत्रस्य वर्तते। तद् उदाहरणे इतोपि स्पष्टी भविष्यति। वयम् अस्यैव उदाहरणस्य, अस्य एव सूत्रार्थस्य उदाहरणे सकृत् समन्वयनं कुर्मः। समन्वयनं कृत्वा द्रक्ष्यामः अर्थस्य स्पष्टीकरणं करिष्यामः। कथयति प्रसिद्धदेशग्रहणार्थः इति शब्दः, अर्थात् प्रसिद्धदेशः एव गम्यमानः भवति, यः कोऽपि देशः अप्रसिद्धः न।
तदर्थं सूत्रे इति शब्दः प्रयुक्तः वर्तते इत्यर्थः। सम्यक्। अग्रे उच्यते मतुपोपवादः नाम तदस्यास्त्यस्मिन् इति मतुप् इत्यस्मिन् तदस्यास्त्यस्मिन् इत्यस्मिन् अर्थे मतुप् इति प्रत्ययः विहितः वर्तते। तस्य अयम् अपवादः वर्तते। तेन अत्र मतुप् अन्यथा प्राप्यमाणः आसीत्। सः मतुप् तत्र देशे अभिधेये गम्यमानेन अपेक्षितः। अतः अयम् अपवादः अत्र आरभ्यते इत्यर्थः। समीचीनम्। ततः उदाहरणमधुना पश्यामः। किमुच्यते? उदुम्बराः सन्ति अस्मिन् देशे। औदुम्बरः देशः सः। सम्यक्। तर्हि पश्यन्तु, प्रकृते उदुम्बराः सन्ति अस्मिन् देशे इति तु विग्रहः। सम्यक्। ततः तत्र उदुम्बर इति प्रथमान्तात् शब्दात् तत्र उदुम्बुर्जस् इति वस्तुतः यथा सुबन्तादेव तद्धितोत्पत्तिः भवति इति नियमः अस्माभिः पठितः। अतः सामान्येन कथयन् भवामि, नाम तस्मात् शब्दात् वा अमुकशब्दात् वा इति। वस्तुतः सुबन्तादेव तद्धितोत्पत्तिः, तत्तु अस्माभिः नैव विस्मर्तव्यं। सम्यक्। आं, तर्हि तत्र किमुच्यते? आम्, उदाहरणं। तर्हि उदुम्बराः नाम वृक्षविशेषाः, एवं किल? कस्यचित् वृक्षस्य नाम भवति। हिन्दीभाषायां गूलर् इति उच्यते। अतः उदुम्बराः सन्ति यस्मिन् देशे, सः देशः औदुम्बरः देशः। सम्यक्। तर्हि तदस्मिन् अस्ति इति अर्थः अस्ति एव। तर्हि प्रकृते प्रथमान्तं नाम विग्रहे प्रथमान्तं किम् अस्ति? उदुम्बरशब्दः वर्तते। तस्मात् उदुम्बरशब्दात् प्रकृते कः प्रत्ययः? औत्सर्गिकः अण्। सम्यक्। तर्हि कस्मिन् अर्थे? तदस्मिन् अस्ति, तत् अस्मिन् अस्ति इत्यस्मिन् अर्थे। तर्हि का स्थितिः? उदुम्बर अण्, अणित्वात् आदिवृद्धिः, तद्धितेषु च अमादेः इत्यनेन। औदुम्बर अ, रेफोत्तरवर्तिनः अकारस्य लोपः। औदुम्बरा इति। सम्यक्। सुप्रत्ययः सस्यऋत्वविसर्गे औदुम्बरः इति। इदानीं व्याख्यात्रा यः सूत्रस्य अर्थः उक्तः तस्य उत्तरार्धं पश्यन्तु। किम् उक्तवान्? प्रत्ययान्तेन प्रकृतिनामके देशे गम्ये इत्यर्थः। नाम प्रत्ययान्तः शब्दः कः? औदुम्बर इति शब्दः। प्रकृतिः का तस्य प्रकृतेः? तस्य प्रत्ययस्य प्रकृतिः का इति चेत् उदुम्बर इति प्रकृतिः अस्ति। अतः प्रकृतिनामके देशः नाम प्रकृत्या एव तस्य देशस्य नामकरणम् अथवा नामप्रसिद्धिः स्यात्। नाम प्रकृतेः यत् स्वरूपं शब्दस्य, सा एव प्रकृतिः तस्य देशविशेषस्य कथनाय अपि प्रयुक्ता स्यात्। तया प्रकृत्या एव देशः अपि गम्यमानः स्यात्, यस्य प्रत्ययस्य सा प्रकृतिः वर्तते। अत्र अस्माभिः तदस्मिन् अस्ति इत्यस्मिन् अर्थे अण् प्रत्ययः विहितः, परन्तु एतेन अणा यस्याः प्रकृतेः एषः अण् विहितः वर्तते, तादृशप्रकृतिप्रत्ययसमुदायेन प्रकृते कश्चन देशार्थः विवक्षितः, कश्चन देशः गम्यमानः स्यात् इति सूत्रस्य अर्थः भवति। अतः औदुम्बरः नाम कश्चन देशः। कुतः? उदुम्बराः तस्मिन् देशे सन्ति इति तत्र अर्थः इति विग्रहेण ज्ञायते। विग्रहश्च प्रयोगाधीनः, लोके प्रयोगः अस्ति तादृशाः। तस्मिन् देशे उदुम्बराः वर्तन्ते, अतः सः देशः औदुम्बरः देशः इत्युच्यते। सम्यक्। आम्, ऐतिह्यदृष्ट्या प्रसिद्धः कः सः देशः इति एतदर्थं तु तत्र ऐतिह्यम् एव द्रष्टव्यं। यद्यपि उदुम्बरवृक्षाः प्रायशः सर्वत्रापि भवन्ति, समग्रे भारते प्रायशः भवन्ति, सर्वस्मिन्नपि राज्ये,
परन्तु विशेषेण यत्र आधिक्येन एकत्र येषां तेषां प्रसिद्धिः वर्तते, नाम अत्र आधिक्येन वा अथवा विशेषेण अत्र भवन्ति, सः देशः औदुम्बरः देशः इति तत्र अस्माभिः अवगन्तव्यं भवति। सम्यक्। तर्हि चतुर्षु अर्थेषु, नाम अस्मिन् सूत्रे, अस्मिन् प्रकरणे या प्रधाना चतुर्थी वर्तते, क्षन्तव्यः चतुरर्थी वर्तते, सा तस्यां चतुरर्थ्यां प्रथमः अयम् अर्थः भवति, तदस्मिन् अस्ति इति देशे तन्नाम्नि इति। समीचीनं। ततः तत्र एकः अर्थः पठितः, इदानीम् अपरम् अर्थं पठितुं वयम् अग्रिमं सूत्रं प्रति गच्छामः। समीचीनम्। अग्रिमं सूत्रं तत्र भवति तेन निर्वृत्तम् इति। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। तेन इति तृतीयाविभक्तेः एकवचनं भवति। निर्वृत्तम् इति प्रथमाविभक्तेः एकवचनं भवति। प्रकृतसूत्रं प्रति तत्र तदस्मिन् अस्ति इति देशे तन्नाम्नि इत्यस्मात् सूत्रात् देशे तन्नाम्नि इत्यनयोः पदयोः अनुवर्तनं भवति। तद्धिताः इति अनुवर्तते ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि प्रकृते लभ्यते। सम्यक्। ततः अत्र अर्थः कर्तव्यः। व्याख्याता तत्र किं कथयति इति पश्यन्तु। देशे तन्नाम्नि इत्यनुवर्तते। अस्तु, सत्यम्, अनुवर्तते। तेन निर्वृत्तम् इत्यस्मिन् अर्थे निर्वृत्तम् इत्यस्य अर्थः कः नाम निर्मितम् इति अर्थः। तेन निर्वृत्तम् अर्थात् तेन निर्मितम् इति। तर्हि तत्र उच्यते तेन निर्वृत्तम् इत्यर्थे तृतीयान्तात् अणादयः स्युः इति। तृतीयान्तात् कुतः? यतः अस्मिन् सूत्रे प्रथमं पदं तृतीयान्तं वर्तते इति। तर्हि तेन निर्वृत्तम् अर्थात् तेन निर्मितं, तेन यस्य निर्माणं कृतम् इत्यस्मिन् अर्थे तृतीयान्तात् अणादयः स्युः तन्नाम्नि देशे इत्यर्थः। नाम अत्रापि तदेव प्रकृतिप्रत्यययोः समुदायेन अत्र देशार्थः गम्यमानः स्यात् इति। एवं किल? नाम तदेव यस्मात् अस्माभिः प्रत्ययः क्रियते तस्य या प्रकृतिः वर्तते तन्नामके देशे गम्यमाने इत्यर्थः। नाम प्रकृतितः एव तस्य देशस्य नाम स्यात् इति। अतः तत्र उदाहरणं दीयते। यतः सूत्रार्थः सरल एव इति कृत्वा मूले किमपि नोक्तं, तस्य उदाहरणम् उच्यते। किम्? कुशाम्बेन निर्वृत्ता नगरी कौशाम्बी नगरी इति। कुशाम्बः कश्चन, तेन नाम कश्चन जनः इत्यर्थः। तेन जनेन कुशाम्बेन निर्वृत्ता नगरी इत्यस्मिन् अर्थे अथवा कौशाम्बेन निर्वृत्ता इत्यस्मिन् अर्थे प्रकृते अणप्रत्ययः। केन? तृतीयान्तेन। विग्रहे तृतीयान्तं किं? कुशाम्बेन। अतः कुशाम्ब इत्यस्मात् शब्दात् अणप्रत्ययः। अणः णित्वात् आदिवृद्धिः कौशाम्ब भत्वात् बकारोत्तरवर्तिनः अकारस्य लोपः कौशाम्ब कौशाम्ब। कौशाम्ब इति अणप्रत्ययान्तः शब्दः इति कृत्वा तत्र तन्नाम स्त्रियां, यतः नगरी खलु निर्वृत्ता वर्तते, तर्हि नगर्याः विशेषणमत्र द्रष्टव्यम्। अतः स्त्रियां तत्र टिड्ढाणयद्वयसजत्यनेन सूत्रेण अणप्रत्ययः कर्तव्यः। अतः कौशाम्ब अण भत्वात् अलोपः कौशाम्ब
नैव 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 ङीप् प्रत्ययः स्त्रीलिङ्गे ङीप् प्रत्ययः कर्तव्यः। अतः कौशाम्ब इ भत्वात् अलोपः, कौशाम्ब इ कौशाम्बी, सुप्रत्ययः सस्यऋत्विसर्गे सति क्षन्तव्यः, सुप्रत्ययः सोर्लोपः केन हल्ङ्याभ्यो दीर्घात् सुरिस्य वृत्तं हल्, कौशाम्बी इति लभ्यते इत्यर्थः। सम्यक्। ततः तत्र कौशाम्बी इति रूपं सिद्धम्। अत्र वृत्तिकारेण अन्यानि अपि उदाहरणानि दत्तानि सन्ति। यथा सहस्रेण निर्वृत्तः दुर्गः साहस्रः दुर्गः, एवं किल। इदमपि एकम् उदाहरणं प्रदत्तं वर्तते, भवतु नाम। एवञ्च अयं द्वितीयः अर्थः अस्यां चतुरर्थ्याम् अस्माभिः पठितः। इदानीम् अस्याः चतुरर्थ्याः तृतीयः अर्थः अस्माभिः अग्रिमसूत्रेण पठ्यते। अग्रिमं सूत्रं भवति तस्य निवासः इति। सम्यक्। तत्र प्रथमं पदं तस्य, तच्छब्दस्य षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। निवासः, निवासः इति निवास इति शब्दस्य प्रथमाविभक्तेः एकवचनं भवति। सम्यक्। प्रकृते अपि कथयति व्याख्याता, पश्यन्तु। तन्नाम्नि देशे इत्येव, अर्थात् तदस्मिन् अस्ति इति देशे तन्नाम्नि इत्यस्मात् सूत्रात् तत्र देशे तन्नाम्नि इति अनुवर्तते इत्यर्थः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति लभ्यते। सम्यक्। सूत्रार्थं पश्यन्तु, व्याख्याता कथयति। तस्य निवासः इत्यर्थे षष्ठ्यन्तात् अणादयः स्युः। सम्यक्। तन्नाम्नि देशे इत्यर्थे, अर्थात् प्रत्ययान्तेन प्रकृतिनामके देशे गम्ये, यथा पूर्वम् अवगतं तद्वद् अत्रापि। परन्तु प्रत्ययविधानं यस्मात् भवति तद्भिन्नं वर्तते, अर्थश्च तत्र भिन्नः वर्तते इति। सम्यक्। अग्रे व्याख्यात्रा या पङ्क्तिः उच्यमाना अस्ति तस्याः पङ्क्तेः कथनात् पूर्वम् उदाहरणं साधयित्वा आगच्छामः। उदाहरणं भवति तत्र शिबीनां निवासः देशः शैबः इति। नाम तत्र शिबीनां निवासः देशः इति आदौ विग्रहः क्रियते। तर्हि षष्ठ्यन्तं किं तत्र शिबीनाम् इति, तत्र मूलशब्दः कः? मूलशब्दः तत्र शिबि इति इकारान्तः शब्दः तत्र मूलशब्दः वर्तते। अतः तस्मात् इकारान्तात् शब्दात् शिबि इत्यस्मात् तत्र नाम शिबि आम् इति सुबन्तात् तस्य निवासः इत्यस्मिन् अर्थे अणप्रत्ययः भवति। शिबि अण आदिवृद्धिः, शैबि भत्वात् बकारोत्तरवर्तिनः अकारस्य लोपः, शैब शैब, सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शैबः, अर्थात् कश्चन देशः तस्य नाम शैबः वर्तते। किमर्थं तस्य नाम शैबः वर्तते? यतः शिबीनां तत्र निवासः वर्तते, अतः तस्य नाम शैबः वर्तते इत्यर्थः। सम्यक्। इति तु उदाहरणं। वृत्तिकारेण तत्र अन्यानि अपि उदाहरणानि दत्तानि वर्तन्ते। यथा उत्सानां निवासः ग्रामः, औत्सो ग्रामः। नाम ग्रामशब्दोऽपि तत्र देशपदवाच्यः गृहीतुं शक्यते इति तस्य उदाहरणेन ज्ञायते। कुरूणां निवासः ग्रामः कौरवः, एवमेव आम्बष्ठः इति। जनपदे अभिधेये तु अग्रे लुपादिकं वक्ष्यते, जनपदे लुप् इति। अस्तु, सः विषयः भिन्नः, सः प्रकृतग्रन्थे सद्यः नारब्धः, अतः वयमपि अग्रे एव द्रक्ष्यामः। भवतु। एतावदुक्त्वा अग्रे किं कथयति व्याख्याता तद्द्रष्टव्यं। पश्यन्तु। तत्र स्वत्ववान् विषयः, नाम प्रकृते यः विषयः वर्तते सः स्वत्ववान् वर्तते।
स्वः नाम स्वकीयः, स्वस्य भावः स्वत्वं, स्वत्वम् अस्य अस्ति इति स्वत्ववान्, सः कः, सः विषयः। एवं खलु। तत्र उच्यते शिवीनां निवासः इति खलु उच्यते। तर्हि स्वः कः इति चेत् निवासः। यथा राज्ञं पुरुषः इत्यत्र स्वस्वामिभावात् सम्बन्धः भवति खलु। तत्र स्वः कः भवति इति चेत् पुरुषः भवति। स्वत्ववान् कः भवति इति चेत् राजा भवति। नाम स्वः कः भवति, पुरुषः भवति। स्वत्वं कस्मिन् भवति, पुरुषे भवति। तत् स्वत्ववान् कः भवति इति चेत् राजा भवति। राजा तत्र विषयः। एवं किल। यतः स्वस्वामिभावात् सम्बन्धः तत्र अत एव खलु गम्यते। अतः प्रकृते यः विषयः वर्तते सः स्वत्ववान् वर्तते। तर्हि अत्र कथं सम्बन्धः नाम शिबीनां निवासः नाम एषः सूत्रात् अतिरिक्तः विषयः उच्यते। यद्यपि सूत्रसम्बद्धः एव विषयः, परन्तु न्यायशैल्या किमपि अतिरिक्तं कथयन् अस्ति। अतः तत्रापि समन्वयनं कुर्मः, चिन्ता नास्ति। यथाशक्यं यथामति च भवतु। तर्हि स्वत्ववान् विषयः नाम शिबीनां निवासः नाम राज्ञः पुरुषः इतिवत् शिबीनां निवासः इत्यत्र निवासः वर्तते स्वः, तस्मिन् स्वत्वं वर्तते। तत् स्वत्ववान् कः वर्तते इति चेत् के वर्तन्ते इति चेत् शिवयः वर्तन्ते। सम्यक्। तर्हि विषयः शिवयः, निवासस्तु स्वः अर्थात् स्वत्ववान्। अत्र नाम स्वत्वं निवासे वर्तते, विषयत्वं शिबिषु वर्तते इत्यर्थः। नाम अस्य अर्थम् एवम् अवगच्छन्तु भवन्तः इति कथयन् अस्ति एषः दार्शनिकशैल्या तावदेव। अग्रे कथयति निवासस्तु नाम यः निवासः वर्तते, यः स्वः वर्तते, वसतिमात्रं अस्वत्वसाधारणम् इत्याहुः। नाम यः निवासः वर्तते सः तु वसतिमात्रं नाम वसतिः, निवासः अर्थात् वसतिः, यत्र वासः क्रियते इति। तस्मिन् स्वत्वमपि वर्तते, अस्वत्वमपि वर्तते। नाम यदा तु वाक्यं वयम् एवं कथयामः शिबीनां निवासः, तदा तस्य स्वत्वं। यदा केषां सः निवासः इति नोच्यते, केवलं निवासः इत्येव उच्यते, तदा तस्य अस्वत्वं। यथा पुरुषः इति वदामः तदा तस्य अस्वत्वं। परन्तु यदा राजपुरुषः इति वदामः अथवा राज्ञः पुरुषः इति वदामः तर्हि तस्य स्वत्वं भवति इत्यर्थः। तद्वत् प्रकृते अपि तच्च विवक्षादीनं प्रसङ्गाधीनञ्च। यदा सः निवासः केषाम् इति पृच्छ्यते तदा तस्मिन् स्वत्वं, यदा केषाम् इति नोच्यते निवासः तावदेव इत्येव उच्यते तदा तस्मिन् अस्वत्वं, तदा सः विषयः एव भवति इति उच्यते। इति काचित् पङ्क्तिः मध्ये व्याख्यात्रा विशिष्टा उक्ता। अस्याः बोधः नापि जायते चेत् क्लेशो नास्ति। अग्रे गच्छता कालेन अग्रिमेषु सूत्रेषु अस्य अर्थः अस्माभिः प्रकारान्तरेण अपि ज्ञातः भविष्यत्येव। समीचीनम्। एवं तर्हि एषः तृतीयः अर्थः, तेन तस्य निवासः। सम्यक्। इदानीम् अस्माभिः अग्रे चतुर्थः अर्थः द्रष्टव्यः वर्तते। तदर्थं सूत्रम् आरभ्यते। अदूरभवश्च इति सूत्रे द्वे पदे स्तः। एकं पदम् अदूरभवः इति, द्वितीयं पदं च इति। तत्र अदूरभवः इति अदूरभव इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं भवति। ततश्च च इति पदम् अव्ययपदं भवति। न दूरम् अदूरम् एवं नञ तत्पुरुषो भवति। अदूरे भवः अदूरभवः इति प्रकृतसूत्रं प्रति तस्य निवासः इत्यस्मात् सूत्रात् तस्य देशे तन्नाम्नि नाम तदस्मिन् अस्ति इति देशे तन्नाम्नि इत्यस्मात् सूत्रात् देशे तन्नाम्नि तद्धिताः इति ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वं लभ्यते। सम्यक्। तदेव व्याख्याता कथयति तस्य इति तन्नाम्नि देशे इति च अनुवर्तते, नाम अनयोः द्वयोः अनुवर्तनं भवति इत्यर्थः।
नाम येषां पदानाम् अनुवर्तनं भवति इत्यर्थः। ततः सूत्रार्थं कथयति, किं कथयति पश्यन्तु। तस्य अदूरभवः इत्यस्मिन् अर्थे तत्र षष्ठ्यन्तात् अणादयः स्युः। तस्य इति अनुवर्तते खलु, अतः षष्ठ्यन्तमेव ग्राह्यं, यस्मात् प्रत्ययाः विधातव्याः। अतः अणादयः स्युः तन्नाम्नि देशे इत्यर्थः। नाम प्रत्ययान्तेन प्रकृतिनामके देशे गम्यमाने इत्यर्थः। समीचीनं। तर्हि अत्र अर्थे किञ्चित् भेदः अस्ति। अदूरभवः इति अर्थः अत्र स्वीक्रियते। न दूरभवः, अदूरभवः अर्थात् समीपस्थः इत्यर्थः। तर्हि उदाहरणं पश्यन्तु। विदिशायाः अदूरभवं नगरं वैदिशम् इति। तत्र विदिशा काचित् नगरी, समीचीनं। तस्याः समीपे एव किमपि नगरान्तरं। तर्हि तद् यन्नगरं वर्तते तद् विदिशायाः अदूरभवं वर्तते, अर्थात् बहु दूरे नास्ति तन्नगरं, समीपे एव अस्ति इत्यर्थः। समीपे एव भवं, समीपे एव भवति, दूरे न भवति इत्यर्थः। तर्हि अस्मिन् अर्थे षष्ठ्यन्तात्, षष्ठ्यन्तं किं, विदिशायाः इति। अतः विदिशा इत्यस्मात् शब्दात् अत्र अदूरभवार्थे नगरे, नाम अदूरभवार्थे प्रकृते अण इति प्रत्ययः अथवा अणादयः प्रत्ययाः भवन्ति। सद्यः प्रत्ययविशेषो नोक्तः इति कृत्वा औत्सर्गिकः अण एव प्रवर्त्स्यति। तेन प्रकृते विदिशा अण आदिवृद्धि, वैदिशा भसंज्ञा भत्वात् आकारलोपः, वैदिश आ एवं किल। वैदिश सुप्रत्ययः, तस्य अम् पूर्वरूपं नपुंसकलिङ्गे वैदिशं। तर्हि इदं नगरं वैदिशम् अस्ति, अर्थात् विदिशायाः समीपे वर्तते इति। देशशब्देन नगरस्य, नगरविशेषस्यापि ग्रहणम् अत्र क्रियते इति उदाहरणेन ज्ञायते। समीचीनम्। इति तु सूत्रस्य उदाहरणानि, सूत्रस्य अर्थश्च दृष्टः। इदानीम् अत्र कश्चन विचारः विशिष्टः क्रियते। सः कः विचारः इति चेत् तत्र पश्यन्तु। नन्वत्र चकारः किमर्थः इत्यत आह। नाम प्रकृते चकारः कुतः? अदूरभवः इत्येव उच्यतां। चकारस्य पठनस्य किं प्रयोजनम् इत्यत आह। नाम चकारपाठस्य, चकारपठनस्य अत्र कथयति, प्रयोजनं कथयति। चकारेणेति मूले पश्यन्तु। चकारेण प्रागुक्ताः त्रयः अर्थाः सन्निधाप्यन्ते इति। नाम प्राक् त्रयः, नाम इतः पूर्वं ये त्रयः अर्थाः उक्ताः, तेषां त्रयाणामपि अर्थानां सन्निधिः अत्र स्वीक्रियते। नाम ते त्रयः अपि अर्थाः अत्र सन्निधाप्यन्ते, तेषाम् अत्र स्थापना भवति। स्थाप्यन्ते, सन्निधाप्यन्ते अर्थात् स्थाप्यन्ते इत्यर्थः। तत्र उच्यते, व्याख्याता कथयति, अदूरभव इति विध्यनन्तरं, नाम अदूरभवः इति यः विधिः उक्तः तद्विधेः अनन्तरं प्रागुक्ताः त्रयः अर्थाः पुनरुपस्थाप्यन्ते इत्यर्थः। नाम तेषां पुनः अत्र उपस्थापना भवति, ते पुनः उपस्थाप्यन्ते। किमर्थम् उपस्थाप्यन्ते ते त्रयः अर्थाः? तदेव पृच्छति। किमर्थम् इत्यतः तेनेति मूले पश्यन्तु। तेन वक्ष्यमाणप्रत्ययानां, नाम अस्मिन् चातुरर्थिकप्रकरणे ये प्रत्ययाः वक्ष्यन्ते तेषां प्रत्ययानां चातुरर्थिकत्वं सिद्ध्यति। नाम इतः अग्रे ये प्रत्ययाः वक्ष्यन्ते, एतावता तु अर्थाः उक्ताः। येषु अर्थेषु औत्सर्गिकप्रत्ययद्वारा तत्तद् उदाहरणमपि उक्तं, परन्तु इतः अग्रे ये अर्थाः वक्ष्यन्ते ते अर्थाः, क्षन्तव्य, इतः अग्रे ये प्रत्ययाः वक्ष्यन्ते ते प्रत्ययाः चातुरर्थिकत्वं प्राप्नुयुः। चातुरर्थिकत्वे नाम चातुरर्थिके
ते प्रत्ययाः भवेयुः, अर्थात् एषु चतुर्षु अर्थेषु ते प्रत्ययाः भवेयुः इत्यर्थः। एवं किल? तत्र कथयति अन्यथा सन्निहितत्वात् अदूरभव इत्येव उत्तरविधिषु अनुवर्तेत इति भावः। नाम यदि प्राग् उक्तानां त्रयाणां प्रत्ययानाम् अत्र सन्निधापनं न क्रियेत, नाम अत्र आनीय स्थापनं न क्रियेत अदूरभव इति अर्थानन्तरं, तर्हि इतः अग्रे केवलस्य अदूरभवः इत्यस्यैव अर्थस्य गमनं भविष्यति, नाम अग्रिमेषु प्रत्ययेषु। तर्हि इतः अग्रे ये प्रत्ययाः उच्यमानाः सन्ति अस्मिन् चातुरर्थिकप्रकरणे, ते प्रत्ययाः केवले अदूरभावार्थे एव स्युः, परन्तु ते प्रत्ययाः चतुर्ष्वपि येषु अर्थेषु वक्ष्यन्ते अथवा अपेक्षिताः वर्तन्ते इति एतदर्थमेव प्रकृते चकारग्रहणं क्रियते। यत् पूर्वम् उक्ताः ये त्रयः अर्थाः तान् त्रीन् अर्थान् सम्मेल्य एषः चतुर्थः अर्थः अदूरभवः, एते आहत्य चत्वारः अर्थाः ये वर्तन्ते ते चत्वारः अपि अर्थाः इतः अग्रे तेषां गमनं भवतु। अर्थात् इतः अग्रे ये प्रत्ययाः उक्ताः वर्तन्ते ते प्रत्ययाः येषु चतुर्षु अर्थेषु प्रवर्तेरन् इति तदर्थं प्रकृते चकारग्रहणं कृतम् इति उक्तं खलु। तेन वक्ष्यमाणप्रत्ययानां चातुरर्थिकत्वं सिद्ध्यति। तर्हि किं नाम चातुरर्थिकत्वम्? एतस्य व्युत्पादनं करोति व्याख्याता, कथयति चतुरर्थ्यां भवः इत्यर्थे द्विगोः, नाम चतुरर्थ्यां भवः इत्यस्मिन् अर्थे द्विगुनिष्पन्नः कः? चतुरर्थी इति। चतुर्णाम् अर्थानां समाहारः चतुरर्थी। अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति खलु उच्यते। तर्हि चतुरर्थ्यां भवः इत्यर्थे द्विगोः अध्यात्मादित्वात् ठञ् इति। नाम द्विगुः अयं वर्तते इति कृत्वा प्रकृते अध्यात्मादित्वात्, नाम तद् अध्यात्मादिगणपठितेभ्यः शब्देभ्यः ठञ् प्रत्ययः भवति इति अग्रे वक्ष्यते। अतः प्रकृते अपि ठञ् प्रत्ययः भवति। तस्य सिद्धिः पूर्वम् उक्ता एव मयापि। अतः चातुरर्थिक इति शब्दः सिद्धः भवति इति उच्यते। नाम अत्र समाहारद्विगौ एषा व्यवस्था। तद्धितार्थद्विगौ तु कथयति, यदि तद्धितार्थद्विगुः अत्र आश्रीयेत तर्हि तु द्विगोर्लुगनपत्ते इति लुक् स्यात्। नाम ठञः लुगेव स्यात्। यदि तद्धितार्थद्विगुम् अत्र आश्रयेम तर्हि ठञः श्रवणं न स्यात्। चतुरर्थी इत्येव श्रूयेत, चातुरर्थिक इति न श्रूयेत। अतः एतादृशी तत्र व्युत्पत्तिः आश्रयणीया इत्यर्थः। अग्रे कथयति केचित्तु चतुर्णां सूत्राणाम् अर्थाः चतुरर्थाः नागेशेन एतादृशः अर्थः कृतः वर्तते। शब्देन्दुशेखरे एतादृशः विग्रहः कृतः अस्ति। अतः तत्र कथयति व्याख्याता केचित्तु चतुर्णां सूत्राणाम् अर्थाः चतुरर्थाः तत्र भवाः चातुरर्थिकाः इत्याहुः। ते अत्र समासं कुर्वन्तः सन्ति। नाम चतुर्णां सूत्राणाम् अर्थाः चतुरर्थाः इत्यत्र समासविधानं तु द्रष्टव्यं। यतः दिक्सङ्ख्यसंज्ञायाम् इति नियमात् कया युक्त्या अत्र समासः कर्तव्यः तत्तु द्रष्टव्यं। किं संज्ञात्वम् अत्र गम्यते वा तदपि चिन्तनीयम्। अतः तत्र नाम चतुरर्थाः इति शब्दमादौ संसाध्य ततः कथयन्ति तत्र भवाः चातुरर्थिकाः आहुः अर्थात् इति कथयन्ति इति। अतः चातुरर्थिकशब्दस्य एवम् अर्थः प्रतिपादितः। नाम चतुरर्थ्यां भवाः ते के? ते प्रत्ययाः अर्थात् ये अग्रे वक्ष्यन्ते। चतुरर्थी तु पठिता एतावता अस्माभिः, तदस्मिन् अस्ति इति देशे तन्नाम्नि, तेन निर्वृत्तं तस्य निवासः अदूरभवश्च इति चतुर्थी पठिता। अस्यां चतुर्थ्याम् अग्रे नाम एते चत्वारः ये अर्थाः पठिताः तेषु चतुर्षु अर्थेषु अग्रे प्रत्ययाः वक्ष्यन्ते। नाम इतः अग्रे यः कोऽपि प्रत्ययः वक्ष्यते सः एषु चतुर्षु अर्थेषु भवति। परन्तु येषु चतुर्षु अपि अर्थेषु सः प्रत्ययः कस्मिन् अर्थे ग्राह्यः तत्र
प्रसङ्गः द्रष्टव्यः भवति, सन्दर्भः द्रष्टव्यः भवति, शब्दशक्तिश्च द्रष्टव्या भवति। किं सर्वेषु अपि अर्थेषु सः सः प्रत्ययः तस्मात् शब्दात् शक्यः वा इति सर्वं द्रष्टव्यं। दृष्ट्वा निर्णीय अस्माभिः तत्र प्रतिपादनीयं भवति इत्यर्थः। सम्यक् इति एतदर्थं चकारग्रहणं कृतं वर्तते। अतः अपि च एषापि स्पष्टता अत्र अस्माकं भवति यत् इतः परं ये प्रत्ययाः अस्माभिः पठिष्यन्ते ते प्रत्ययाः येषु चतुर्षु अर्थेषु भविष्यन्ति इत्यर्थः। समीचीनम्। एवञ्च एतावत् उक्त्वा ततः अत्र अग्रे सूत्रान्तरस्य आरम्भः क्रियते। तत्र अग्रिमं सूत्रं भवति ओरैं। साक्षात् अग्रिमम् एव सूत्रं वर्तते। तत्र ओरैं इत्यस्य अर्थं वयं पश्यामश्चेत्, नाम आदौ पदच्छेदं यदि पश्यामः तर्हि तत्र प्रथमं पदं भवति ओः इति, पञ्चमी विभक्तेः एकवचनान्तं तद्भवति। द्वितीयं पदं भवति ऐं इति, ऐं इति प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र उक्तानां चतुर्णामपि अर्थानाम् अनुवर्तनं भवति। तदस्मिन्नस्ति इति देशे तन्नाम्नि तेन निर्वृत्तं तस्य निवासः अदूरभवश्च इति उक्तानां चतुर्णामपि अर्थानाम् अनुवर्तनं भवति इति अवगन्तव्यम्। सम्यक्। किं कथयति व्याख्याता तद्द्रष्टव्यम्। तदस्मिन्नस्ति इत्यादि चतुर्षु अपि नाम साक्षात् सूत्रस्य अर्थं कथयन्नस्ति। मूले तु किमुक्तम् अणोपवादः, नाम औत्सर्गिकः यः अण् प्राप्तः भवति तम् अणं प्रबाध्य अत्र तत्र ऐ इति प्रत्ययः भवति इत्यर्थः। तर्हि कथयति तदस्मिन्नस्ति इत्यादिषु चतुर्षु अर्थेषु प्रथमोच्चारितात् तत्तद्विभक्त्यन्तात् ऐ स्यात्। अणोपवादः नाम अणः अपवादः अयं भवति इत्यर्थः। परन्तु तत्र एतद् अवधानं कर्तव्यम्। प्रथमोच्चारितात् तत्तद्विभक्त्यन्तात् अण् स्यात् अस्तु। तत्तद्विभक्तिः कुतः लभ्यते? तदस्मिन्नस्ति इत्यत्र तत् इत्यनेन प्रथमा विभक्तिः लभ्यते। तेन निवृत्तम् इत्यत्र तेन इति निर्देशेन तृतीया विभक्तिः लभ्यते। पुनः तस्य निवासः अदूरभवश्च इत्यनेन षष्ठी विभक्ति अर्थात् षष्ठ्यन्ता प्रकृतिः लभ्यते इति। परन्तु सा कीदृशी स्यात्? सा उकारान्ता स्यात् इत्यपि वक्तव्यं व्याख्यात्रा। तन्न उक्तवान्। कुतः? यथा ओः इति खलु उच्यते। अतः वस्तुतः सूत्रार्थः कथं ज्ञेयः? प्रथमा तृतीया षष्ठी समर्थात् उवर्णान्तात् प्रातिपदिकात् चतुर्षु अर्थेषु ऐ प्रत्ययः भवति। वृत्तिकारेण स्पष्टतया अर्थः उक्तः। यद्यपि अत्रापि ज्ञायते एव अर्थः, परन्तु वक्तव्यः। उकारान्तात् यतः ओः इति उच्यते तत्र ओः इति पञ्चमी विभक्तिः उक्ता खलु। तस्मात् पञ्चम्यन्तात् अयमर्थः नाम उकारान्तात् इति। तद् उकारान्तं प्रथमान्तम् अपि भवितुमर्हति, तृतीयान्तम् अपि भवितुमर्हति, षष्ठ्यन्तम् अपि भवितुमर्हति। यतः गतचतुर्षु अर्थेषु एतद् विभक्तित्रयम् अस्माभिः पठितं। सम्यक्। तर्हि एषापि स्पष्टता भवति अत्र यद् इतः अग्रे प्रथमान्तेभ्यः वा तृतीयान्तेभ्यः वा षष्ठ्यन्तेभ्यः वा प्रत्ययाः भविष्यन्ति इति। प्रकृतिः उकारान्ता एव अपेक्षिता, प्रत्ययस्तु तत्र अञ् भविष्यति अणं प्रबाध्या इति। समीचीनं। तत्र उच्यते उदाहरणं साधनीयं काक्षतवम् इति।
तत्र कश्चन फलविशेषः तस्य नाम भवति कक्षतु कक्षतु इति एवं सत्यं कक्षतु इति नपुंसकलिङ्गे नैव पुल्लिङ्गे कक्षतुः इति तर्हि मूले कथयति कक्षतु काक्षतवम् इत्येव उच्यते नाम कक्षतु इति शब्दात् उकारान्तात् सुबन्तात् उक्तेषु चतुर्षु अर्थेषु कश्चन यदि सङ्गतः अर्थः अत्र तिष्ठति उपतिष्ठते तर्हि तस्मिन् अर्थे प्रत्ययः भवति इत्यर्थः। तर्हि व्याख्याता कथयति कक्षतुः अस्मिन् इत्यादि विग्रहः नाम कक्षतुः अस्मिन् देशे इत्यादि विग्रहेषु नाम तद् पूर्वं चत्वारः अर्थाः ये उक्ताः तेषु सङ्गतिं दृष्ट्वा तर्हि कक्षतुः अस्मिन् देशे अस्ति इत्यस्मिन् अर्थे वयं कक्षतु इत्यस्मात् शब्दात् अञ इति प्रत्ययं कुर्मः। वस्तुतः अण् इति प्राप्यमाणः आसीत् परन्तु तम् अणं प्रबाध्य प्रकृते अञ् प्रत्ययः भवति इति। अतः कक्षतु अण् आदिवृद्धि काक्षतु अ ओर् गुणः इत्यनेन ओ काक्षतु इत्यत्र उकारस्य गुणः लोपं प्रबाध्य काक्षतो अवादेशः काक्षतव काक्षतव सु अं पूर्वरूपं काक्षतवं नपुंसकत्वम् अत्र लोकादेव ग्राह्यं सम्यक् समीचीनं। कक्षतुः यदि कश्चन जनः तर्हि कक्षतुना निर्मितं काक्षतवं निर्वृत्तं काक्षतवं। कक्षतु इति कश्चन ग्रामविशेषः तर्हि अथवा देशविशेषः तर्हि कक्षतोः अदूर्भवः काक्षतवः एतादृशाः अर्थाः अपि अथवा कक्षतुः कश्चन जनविशेषः तेषां निवासः तर्हि काक्षतवः। परन्तु कक्षतुः इति जनविशेषोऽपि भवति वा नगरविशेषोऽपि भवति वा एतत् सर्वम् अस्माभिः प्रसङ्गाज्ञेयं व्यवहाराज्ञेयं वाङ्मयस्य इतिहासात् ज्ञेयम् सम्यक् किमपि न ज्ञायते तर्हि युक्तियुक्तः अर्थः तत्र ग्राह्यः। अतः एव अत्र कक्षतुः अस्मिन् देशे अस्ति इति सः देशविशेषः काक्षतवम् इत्युच्यते इति अत्र उदाह्रियते इत्यर्थः। समीचीनं। ततः अग्रे किमुच्यते तद्द्रष्टव्यम्। व्याख्याता अग्रिमसूत्रं प्रति प्रविष्टवान् परन्तु तत्र प्रत्युदाहरणमपि अस्ति। किमुक्तं नद्यास्तु परत्वान् मतुपु इति। तत्र नदीवाचकः शब्दः यदि उकारान्तः लब्धः एवं खलु तर्हि तत्र तस्मात् नदीवाचकात् शब्दात् नाम परत्वात् मतु प्रत्ययः एव भविष्यति। तद् अग्रे वक्ष्यते विशेषेण विधानमपि अग्रे वक्ष्यते। नाम तत्र तदस्यास्तस्मिन् इति मतुः इत्यनेन मतुः प्रत्ययः एव भवति। परत्वात् एव तत्र विधानं करिष्यते। यदि नदीवाचकः उकारान्तः अस्ति तथापि उक्तेषु चतुर्षु अर्थेषु अञ् इति प्रत्ययः न भवति अपितु मतुप् प्रत्ययः एव भवति। अतः इक्षवः सन्ति अस्यां नद्याम् अथवा अस्याः नद्याः तीरे तादृशी एषा नदी इक्षुमती नदी भवति। सम्यक्। अतः तत्र इक्षुशब्दः तत्र नाम तत्र इक्षुशब्दः यद्यपि उकारान्तः वर्तते परन्तु नदीवाचकः शब्दः यदि साधनीयः वर्तते तर्हि तत्र उकारान्तात् शब्दात् अञ् न भवति परन्तु मतु प्रत्ययः एव परत्वात् भवति। सः नियमः अग्रे गत्वा वक्ष्यते। इति कश्चन विशेषः अत्र उक्तः। व्याख्यात्रा सद्यः अत्र नोक्तं परन्तु अग्रे
वक्ष्यते, नाम एकं सूत्रम् अस्माभिः पठिष्यते तत्र। यद्यपि तत्र तदस्यास्त्यस्मिन् इति मतुबित्येव उच्यमानं वर्तते, परन्तु तत्र सूत्रान्तरमपि वर्तते। तत्र नद्यां मतुप्, तेन मतुप् विधानं क्रियते वा लुक् क्रियते वा इति तु द्रष्टव्यम्। आम्, तत्र 85तमं सूत्रमेव भवति किं, नद्यां मतुप्, सम्यक्। अतः तेन परत्वात् मतुपत्र वक्ष्यते, मतुपत्र भवति। अतः नदी, नद्यर्थः यदि अस्माभिः विवक्षणीयः वर्तते तर्हि तत्र प्रकृतिः भवतु नाम उकारान्ता, तथापि तस्याः उकारान्तायाः प्रकृतेः ऐ इति न भवति, परन्तु मतुबेव भवति यदि नदी विवक्षणीया इति अत्र उच्यते। तदग्रे स्पष्टीभविष्यति यदा वयं नद्यां मतुप् इति सूत्रं पठिष्यामः तदा। समीचीनम्। अग्रे सूत्रम् अग्रिमं पठनीयम् अस्ति अस्माभिः। अग्रिमं सूत्रं भवति मतोश्च बह्वजङ्गात् इति। तत्र सूत्रस्य पदच्छेदः इत्थं, मतोः इति पञ्चमी विभक्तेः एकवचनं, च इति अव्ययपदम्, अङ्गात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। अतः तत्र नाम विग्रहः द्रष्टव्यः। प्रथमं पदं मतोः इति उक्तं, बह्वच् इति उक्तं खलु तृतीयं पदं, तत्र समासः वर्तते। बहवः अचः यस्मिन् सः बह्वच् बहुव्रीहिः वर्तते। किं किम् अत्र अनुवर्तते तद् द्रष्टव्यम्। ओरञ् इत्यस्मात् ऐ अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतदपि लभ्यते। सम्यक्। चत्वारः ये अर्थाः उक्ताः तेषां चतुर्णामपि अत्र अनुवर्तनम् अस्ति एव। आम्, इदानीं प्रकृते ततः पूर्वं गतसूत्रस्य अन्ते एका पङ्क्तिः मध्ये मया त्यक्ता, तां पङ्क्तिं पुनः पठन् अस्मि। अणोपवादः, एतदनन्तरं किम् उक्तवान्, अञधिकारः सुवास्त्वादिभ्यो ण इति यावत्। आम् आम् आम्, सा पङ्क्तिः मया त्यक्ता, सा द्रष्टव्या। नाम इतः अग्रे सूत्रमेकं पठिष्यते, किं, सुवास्त्वादिभ्यो ण, एवं खलु। तस्मात् सूत्रात् पूर्वं पूर्वं कथं सन्ति सूत्राणि, ओरञ् इत्यस्मात् पश्यन्तु, मतोश्च बह्वजङ्गात्, बह्वचः कूपेषु, उदक्च पिपाशः, सङ्कलादिभ्यश्च, स्त्रीषु सौवीरसाल्वप्राक्षु, सुवास्त्वादिभ्योऽण्, तत्र पुनः अण आरप्स्यते। ततः पूर्वं पूर्वं तत्र अयः अधिकारः वर्तते। अतः तद् उक्तं, तद् गतसूत्रस्य व्याख्यायामेव तत्र व्याख्यात्रा उक्तं। ततः परं मतोश्च इति सः आरब्धवान्, मतोश्च बह्वजङ्गात् इति। समीचीनं। तत्र साक्षात् उदाहरणस्य चर्चाम् आरब्धवान् व्याख्याता। वयं मूले सूत्रार्थचर्चां द्रक्ष्यामः। तत्र कथयति, पश्यन्तु। बह्वच अङ्गं यस्य मतुपः, तादृशः मतुप् बह्वच् भवति। तादृशं मतुबन्तं बह्वच् भवति। पुनः पश्यन्तु मूले, बह्वच अङ्गं यस्य मतुपः तदन्तात्, नाम तादृशः मतुप् प्रत्ययः यस्य शब्दस्वरूपस्य अन्ते भवति, यस्य बह्वच्, यत् शब्दस्वरूपं बह्वच् भवति। सम्यक्।
नाम मतु प्रत्ययः अपि अन्ते अपेक्षितः, परन्तु तच्छब्दस्वरूपं बह्वच् स्यात्, बहवः अचः तत्र स्युः। तदन्तात् ऐ भवति, न अण्, नाम तदन्तात् शब्दात् ऐ प्रत्ययः भवति, अण् तु न भवति इत्युच्यते। सम्यक्। इति सूत्रस्य अर्थः दृष्टः। उदाहरणानि वयम् अग्रिमे पाठे द्रक्ष्यामः। समीचीनम्। अद्य तावत् अत्रैव अस्य पाठस्य उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च चातुरर्थिकप्रकरणस्यास्य प्रथमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।